नमस्कारः मित्राणि। संस्कृतभाषायाम् एकवचनं द्विवचनं बहुवचनम् इति वचनत्रयमस्ति इति पूर्वमेव वयं ज्ञातवन्तः। अद्य रामशब्दस्य 7 विभक्तिषु 3 वचनेषु रूपाणि पश्यामः। अकारान्तः पुल्लिङ्गः रामशब्दः रामः रामौ रामाः प्रथमा रामं रामौ रामान् द्वितीया रामेण रामाभ्यां रामैः तृतीया रामाय रामाभ्यां रामेभ्यः चतुर्थी रामात् रामाभ्यां रामेभ्यः पञ्चमी रामस्य रामयोः रामाणां षष्ठी रामे रामयोः रामेषु सप्तमी हे राम हे रामौ हे रामाः सम्बोधनप्रथमा।